जय शनिदेव। भक्तों, शनिदेव कर्मों के अनुसार फल देते हैं और आज के युग में हम सभी से जाने अनजाने पाप कर्म होते ही रहते हैं। इन जाने अनजाने पापों के बुरे फल से बचने, शनिदेव की कठोर दृष्टि से बचने व उनको प्रसन्न करने के लिए आज मैं आप सभी के लिए लेकर आया हूँ शनिदेव का बड़ा ही प्रभावशाली वैदिक मंत्र। पहले आपको शनिदेव के शुभ और अशुभ प्रभाव के बारे में थोड़ी जानकारी दे देता हूँ। उससे पहले निवेदन है कि आप वीडियो को लाइक करें, मेरे इस चैनल को सब्सक्राइब करके बेल आइकन के बटन को ज़रूर दबा दें ताकि आगे आने वाले सभी वीडियोस आपके लिए उपलब्ध हो जाए। तो भक्तों, शनिवार का दिन न्याय के देवता शनिदेव को समर्पित है। इस दिन शनिदेव को प्रसन्न करने के लिए तरह तरह के उपाय किए जाते हैं। शनिदेव जिन पर प्रसन्न होते हैं उन लोगों को हर काम में सफलता मिलती है। शनिदेव की कृपा प्राप्त करने में मंत्रों का विशेष योगदान होता है। वैसे तो शनिदेव के मंत्रों का जाप कभी भी किया या सुना जा सकता है, लेकिन कुछ खास परिस्थितियों में इसे अनिवार्य माना गया है। अगर इन परिस्थितियों में शनि मंत्र का जाप ना किया जाए या ना सुना जाए तो इसके परिणाम घातक हो सकते हैं। जब आप पर शनि का दोष और 7.5 हो तो शनि मंत्र का जप करना या सुनना अनिवार्य हो जाता है। शनिदेव के दुष्प्रभाव से दुर्घटना होने की संभावना बढ़ती है। आपको बहुत संघर्ष का सामना करना पड़ सकता है। शनि दोष के कारण जीवन में बहुत सारी कठिनाइयाँ आती हैं। शनिदेव की टेढ़ी दृष्टि की वजह से व्यक्ति के बने बनाए काम ठीक मौके पर बिगड़ जाते हैं। ऐसी स्थितियों से बचने के लिए व शनिदेव को प्रसन्न रखने के लिए शनि के मंत्र का जाप जरूर करना या सुनना चाहिए। तो चलिए शुरू करते हैं मंत्र, लेकिन उससे पहले फिर से निवेदन कि आप इस वीडियो को पूरा अंत तक सुने। 108 बार जब चलेगा, 108 बार पूरा सुनना है और वीडियो को लाइक करके चैनल को सब्सक्राइब जरूर करें। तो आज का मंत्र इस प्रकार है। ओम नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड संभूतं तं नमामि शनैश्चरम्। ॐ नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड संभूतं तं नमामि शनैश्चरम्। ॐ नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड संभूतं तं नमामि शनैश्चरम्। ॐ नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड संभूतं तं नमामि शनैश्चरम्। ॐ नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड संभूतं तं नमामि शनैश्चरम्। ॐ नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड संभूतं तं नमामि शनैश्चरम्। ॐ नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड संभूतं तं नमामि शनैश्चरम्। ॐ नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड संभूतं तं नमामि शनैश्चरम्। ॐ नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड संभूतं तं नमामि शनैश्चरम्। ॐ नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड संभूतं तं नमामि शनैश्चरम्। ॐ नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड संभूतं तं नमामि शनैश्चरम्। ॐ नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड संभूतं तं नमामि शनैश्चरम्। ॐ नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड। सम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं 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 तं नमामि शनैश्चरम्। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं।